मार्गशीर्ष मासे विष्णु सहस्त्रनाम भागवत गीता गजेंद्र मोक्षं च अवश्यं पाठयन्तु। एतेन पूर्वजानां मोक्षः भवति, जीवने सुखम् अपि भवति। मार्गशीर्ष मासे तामसन्नं न खादन्तु। अस्मिन् मासे शिशिरस्य ऋतुः चरमस्थाने भवति। एतादृशे सति दधि जीरा दिशितवस्तूनि परिहरन्तु। कटुवचनानि न वदन्तु। अत्र प्रदत्ता सूचना केवलं धारणासु सूचनासु च आधारिता अस्ति। कस्यापि सूचनायाः विश्वासस्य वा कार्यान्वयनात् पूर्वं विशेषस्य ज्ञानस्य परामर्शं कुर्वन्तु। शुभं भवतु। धन्यवादः।